किङ्गिग्गस्विद्वनम् वनग्गस्वित्किङ्गिग्गस्विद्वनम् स्विद्वनम् वनग्गस्वित्स्विद्वनङ्गः को वनग्गस्वित्स्विद्वनङ्गः वनङ्गः को वनम् वनङ्ग उसस उको वनम् वनङ्ग उसः क उसस उकः क उस वृक्षो वृक्षः स उकः क उस वृक्षः स वृक्षो वृक्षः स वृक्ष आसा स वृक्षः स वृक्ष आसा वृक्ष आसा स वृक्षो वृक्ष आसयतो यत आस वृक्षो वृक्ष आसयतः आसयतो यत आसासयतो द्यावा पृथिवी द्यावा पृथिवी यत आसासयतो द्यावा पृथिवी यतो द्यावा पृथिवी द्यावा पृथिवी यतो यतो द्यावा पृथिवीरिष्टदक्षुर्निस्तदक्षुर्द्यावा पृथिवी यतो यतो द्यावा पृथिवीरिष्टदक्षुः द्यावा पृथिवीरिष्टदक्षुर्निस्तदक्षुर्द्यावा पृथिवी द्यावा पृथिवीनिष्टदक्षुः द्यावा पृथिवी द्यावा पृथिवी निस्तदक्षुरिति तदक्षुः मनीषिणो मनसा मनसा मनीषिणो मनीषिणो मनसा पृच्छत पृच्छत मनसा मनीषिणो मनीषिणो मनसा पृच्छत मनसा पृच्छत पृच्छत मनसा मनसा पृच्छतेदित् पृच्छत मनसा मनसा पृच्छतेत् पृच्छतेदित् पृच्छत पृच्छतेदुदत्तद्वित् पृच्छत पृच्छतेदुदत् इदुदत्तद्विदिदुकद्यद्यत्तद्विदिदुकद्यत् ऊय्योम् तद्यद्यत्तद्यदध्यतिष्ठदध्यतिष्ठद्यत्तद्यदध्यतिष्ठद् यदध्यतिष्ठदध्यतिष्ठद्यद्यदध्यतिष्ठद्भुवनानि भुवनान्यद्यतिष्ठद्यद्यदध्यतिष्ठद्भुवनानि अध्यतिष्ठद्भुवनानि भुवनान्यध्यतिष्ठदध्यतिष्ठद्भुवनानि धारयन् धारयन् भुवनान्यध्यतिष्ठदध्यतिष्ठद्भुवनानि धारयन् अध्यतिष्ठदित्यधि अधिष्ठद् भुवनानि धारयन् धारयन् भुवनानि भुवनानि धारयन् धारयन्निधारयन् याते देयाया ते धामानि धामानि देयाया ते धामानि धामानि ते धामानि परमाणि परमाणि धामानि ते धामानि परमाणि धामानि परमाणि परमाणि धामानि धामानि परमाणि या परमाणि धामानि धामानि परमाणि या परमाणि या परमाणि परमाणि या वमा वमा या परमाणि परमाणि या वमा वमा या वमा या वमा या वमा या वमा या मध्यमा मध्यमा या वमा या मध्यमा मध्यमा या मध्यमा विश्वकर्मन् विश्वकर्मन् मध्यमा या मध्यमा विश्वकर्मन् मध्यमा विश्वकर्मन् विश्वकर्मन् मध्यमा मध्यमा विश्वकर्मन् नुतोत विश्वकर्मन् मध्यमा मध्यमा विश्वकर्मन् नुता विश्वकर्मन् नुतोत विश्वकर्मन् विश्वकर्मन् नुते मे मोद विश्वकर्मन् विश्वकर्मन् नुदेमा विश्वकर्मन्निति विश्वकर्मन् उदे मोदोदेमा इमे धीमा शिक्षा सखेभ्यः सखेभ्यः शिक्षा सखेभ्यो हविषि हविषि सखेभ्यः शिक्षा सखेभ्यो हविषि सखेभ्यो हविषि हविषि सखेभ्यः सखेभ्यो हविषि स्वधावः स्वधावो हविषि सखेभ्यः सखेभ्यो हविषि स्वधावः सखेभ्यरिति सखेभ्यः हविषि स्वधावः स्वधावो हविषि हविषि स्वधावः स्वयज्ञः स्वयज्ञः स्वधावो हविषि हविषि स्वधावः स्वयम्
स्वयज्ञस्वयज्ञस्वधावस्वधावस्वयञ्यजस्वयजस्व स्वयज्ञस्वधावस्वधावस्वयञ्यजस्व स्वधाव इति स्वधावः स्वयञ्यजस्वयजस्व स्वयज्ञस्वयञ्यजस्व तन्वन् तन्वय्यजस्व स्वयज्ञस्वयञ्यजस्व तन्वम् यजस्व तन्वन् तन्वय् यजस्व यजस्व तन्वम् वृधानो वृधानस्तन्वय् यजस्व यजस्व तन्वम् वृधानः तन्वम् वृधानो वृधानस्तन्वन् तन्वम् वृधानः वृधान इति वृधानः चक्षुषः पिता पिता चक्षुषश्चक्षुषः पिता मनसा मनसा पिता चक्षुषश्चक्षुषः पिता मनसा पिता मनसा मनसा पिता पिता मनसा हि मनसा पिता पिता मनसा हि मनसा मनसा हि धीरो धीरो हि मनसा मनसा हि धीरः हि धीरो धीरो हि धीरो घृतम् घृतम् धीरो हि धीरो घृतम् धीरो घृतम् घृतम् धीरो धीरो घृतमेने एने घृतम् धीरो धीरो घृतमेने घृतमेने एने घृतम् घृतमेने अजनद जनदेने घृतम् घृतमेने अजनद एने अजनद जनदेने एने अजनन्नमाने नम्नमाने अजनदेने एने अजनन्नम् नमाने एने इत्येने अजनन्नम् नमाने नम् नमाने अजनदजनन्नम् नमाने नम् नमाने इति नम् नमाने यदे यज्जडा यदे दन्ता अन्ता इज्जडा यदे दन्ताः इदन्ता अन्ता इदिदन्ता अदगृहन्ता दगृहन्तान्ता इदिदन्ता अदगृहन्ता अन्ता अदगृहन्ता दगृहन्तान्ता अन्ता अदगृहन्त पूर्वे पूर्वे दगृहन्तान्ता अन्ता अदगृहन्त पूर्वे अदगृहन्त पूर्वे पूर्वे दगृहन्ता दगृहन्त पूर्वादात् पूर्वे दगृहन्ता दगृहन्त पूर्वात् पूर्वादात् पूर्वे पूर्वादिदात् पूर्वे पूर्वादित् आदिदादादिद्या वा पृथिवी द्या वा पृथिवी इदादादिद्या वा पृथिवी इद्या वा पृथिवी द्या वा पृथिवी इदिद्या वा पृथिवी अप्रथेतामप्रथेतान्द्या वा पृथिवी इदिद्या वा पृथिवी अप्रथेताम् द्या वा पृथिवी अप्रथेतामप्रथेतान्द्या वा पृथिवी द्या वा पृथिवी अप्रथेताम् द्या वा पृथिवी इदिद्या वा पृथिवी अप्रथेतामित्यप्रथेताम् परिद्या वा पृथिवी द्या वा पृथिवी परिपरिद्या वा पृथिवी सद्यः सद्यो द्या वा पृथिवी परिपरिद्या वा पृथिवी सद्यः द्या वा पृथिवी सद्यः सद्यो द्या वा पृथिवी द्या वा पृथिवी सद्य इत्रेत्वा सद्यो द्या वा पृथिवी द्या वा पृथिवी सद्य इत्वा द्या वा पृथिवी इदित्या वा पृथिवी सद्य इत्रेत्वा सद्यः सद्य इत्वा परिपरीत्वा सद्यः सद्य इत्वा परि इत्वा परिपरीत्वेत्वा परिलोकान् लोकान् परीत्वेत्वा परिलोकान् परिलोकान् लोकान् परिपरिलोकान् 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 परि लोकान् परिपरिलोकान् लोकान् परिदिशो दिशः परिलोकान् लोकान् परिदिशः परिदिशो दिशः परिपरिदिशः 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 परि दिशः परिपरिदिशो दिशः परिस्वस्वः परिदिशो दिशः परिस्वः परिस्वस्वः परिपरिस्वः सरिदिस्वः ऋतस्य तन्तुम् तन्तुमृतस्य ऋतस्य तन्तुम् विततम् विततम् तन्तुमृतस्य ऋतस्य तन्तुम् विततम्
तन्त्वम् विदधम् विदधम् तन्त्वम् तन्त्वम् विदधम् विसृज्य विसृज्य विदधम् तन्त्वम् तन्त्वम् विदधम् विसृज्य विदधम् विसृज्य विसृज्य विदधम् विदधम् विसृज्य तत्तद्विसृज्य विदधम् विदधम् विसृज्य तत् विदधमिति विदधम् विसृज्य तत्तद्विसृज्य विसृज्य तदपश्यदपश्यत् तद्विसृज्य विसृज्य तदपश्यत् विसृज्येति विसृज्य तदपश्यदपश्यत् तत्तदपश्यत् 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 तत् अपश्यत् तत्तदपश्यदपश्यत् तदभवदभवत् तदपश्यदपश्यत् तदभवत् तदभवदभवत् तत्तदभवत् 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 तत् अभवत् तत्तदभवदभवत् तदा आसीदासीत् तदभवदभवत् तदा आसीत् तदा आसीदासीत् तत्तदा आसीत् आसीदित्यासीत् सदसस्पतिम् पदिभ्यः सदसस्सदसस्पतिमद्भुतमद्भुतम् पदिभ्यः सदसस्सदसस्पतिमद्भुतम् पतिमद्भुतमद्भुतम् पतिम् पतिमद्भुतम् प्रियम् प्रियमद्भुतम् पतिम् पतिमद्भुतम् प्रियम् अद्भुतम् प्रियम् प्रियमद्भुतमद्भुतम् प्रियमिन्द्रस्येन्द्रस्य प्रियमद्भुतमद्भुतम् प्रियमिन्द्रस्य प्रियमिन्द्रस्येन्द्रस्य प्रियम् प्रियमिन्द्रस्य काम्यम् काम्यमिन्द्रस्य प्रियम् प्रियमिन्द्रस्य काम्यम् इन्द्रस्य काम्यम् काम्यमिन्द्रस्येन्द्रस्य काम्यम् काम्यमिति काम्यम् सनिम् मेधाम् मेधाग्र सनिग्र सनिम् मेधामयाशिषमयाशिषम् मेधाग्र सनिग्र सनिम् मेधामयाशिषम् मेधामयाशिषमयाशिषम् मेधाम् मेधामयाशिषग्रस्वाहा स्वाहायाशिषम् मेधाम् मेधामयाशिषग्रस्वाहा अयाशिषग्रस्वाहा स्वाहायाशिषमयाशिषग्रस्वाहा स्वाहेति स्वाहा निकामे निकामे नो नो निकामे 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 नः पर्जन्यः पर्जन्यो नो निकामे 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 नः पर्जन्यः निकामे निकाम इति निकामे निकामे नः पर्जन्यः पर्जन्यो नो नः पर्जन्यो वर्षतु वर्षतु पर्जन्यो नो नः पर्जन्यो वर्षतु पर्जन्यो वर्षतु वर्षतु पर्जन्यः पर्जन्यो वर्षतु फलवत्यः फलवत्यो वर्षतु पर्जन्यः पर्जन्यो वर्षतु फलवत्यः वर्षतु फलवत्यः फलवत्यो वर्षतु वर्षतु फलवत्यो नः फलवत्यो वर्षतु वर्षतु फलवत्यो नः फलवत्यो नो नः फलवत्यः फलवत्यो न ओषधय ओषधयो नः फलवत्यः फलवत्यो न ओषधयः फलवत्य इति फलवत्यः न ओषधय ओषधयो नो न ओषधयः पच्यन्ताम् पच्यन्तामोषधयो नो न ओषधयः पच्यन्ताम् ओषधयः पच्यन्ताम् पच्यन्तामोषधय ओषधयः पच्यन्ताम् योगक्षेमो योगक्षेमः पच्यन्तामोषधय ओषधयः पच्यन्ताम् योगक्षेमः पच्यन्ताम् योगक्षेमो योगक्षेमः पच्यन्ताम् पच्यन्ताम् योगक्षेमो नो नो योगक्षेमः पच्यन्ताम् पच्यन्ताम् योगक्षेमो नः योगक्षेमो नो नो योगक्षेमो योगक्षेमो नः कल्पताम् कल्पताम् नो योगक्षेमो योगक्षेमो नः कल्पताम् योगक्षेम इति योगक्षेमः नः कल्पताम् कल्पताम् नो नः कल्पताम् कल्पतामिति कल्पताम्